गुरुभ्यो नमः श्री परमगुरुभ्यो नमः श्री परात्परगुरुभ्यो नमः श्री परमेष्ठी गुरुभ्यो नमः श्री सोशाखा गुरुभ्यो नमः श्री कर्मशाखा गुरुभ्यो नमः सर्वेभ्यो गुरुभर्गेभ्यो नमो नमः वन्देऽहं मङ्गलात्मानं भासतु वन्दे विग्रहं याज्ञवैक्यं मुनिश्रेष्ठं कृष्णं हरिहरप्रभः जितेन्द्रियं जितक्रोधः सदा ध्यानपरायणम् आनन्दं निलयं वन्दे योगानन्दमुनिस्मरं वेदान्तवेद्यं सकलादवैद्यं दया सुधासिन्धुरनन्तरूपं श्रीयाज्ञवैद्यं परिपूर्णचन्द्रं श्रीमद्गुरोनित्यमहं नमामि गणनाथ सरस्वती रविशुक्रो बृहस्पति पञ्चैतानि स्मरं नित्यो वेदवाणी प्रवर्तते वन्दे श्री शारदां देवी विष्णाधि पञ्चदेवतः गुरुं च रामचन्द्रं च वासुदेवाभिधानकं वेदस्य शिवो वेदो वेदध्यायि सदा शिव तस्मादित्यप्रयुक्तेन वेद एव सदा पठेत् हरेः ओं गणानां त्वा गणपतिग्नो हवामहे प्रियाणां त्वा प्रियपतिग्नो हवामहे निधेनां त्वा निधेपतिग्नो हवामहे वसो मम श्रीमन्